दशकं 16 फुल। दक्षो नारायण अखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। दक्षो विरिञ्च तनयोथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडशचापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसुखां महितानुभावं यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलवैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिकायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाज भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसं त्विहजुषध्वमिति ब्रुवानः त्वं विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव स्वर्वासि गर्वशमनीं पुनरुर्वशीं तां दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्ण तनुस्त्वमेव। दक्षस्तु धातुरतिलालनया रजोन्धो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धसभवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रुद्धेशमर्दितमकः स तु कृत्तशीर्षः देवप्रसादितहराधतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। नारायण अखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।